श्री गणेश पंचरत्न स्तोत्र। बुधाकरात् मोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासी लोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जनं न ताधिकापदोद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोऽपि भाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। निकान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनं मन्त्राय क्रन्तनम्। हृद्यन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पंचरत्न आदरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। आरोग्यतां दोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिम् अभ्युपैति सोचिरात्। तो ये था श्री गणेश पंचरत्न स्तोत्र।